ॐ श्रौत्रारहन्ति चणैर्गुण्यैर्महर्षिभिरहरतिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते कृत्यप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितम् आणो यि इति। नाम विगतपाठे इदमारब्धमासीत्, परन्तु गतपाठे अत्र सैद्धान्तिकाः विशेषाः केचन दृष्टाः, किञ्च उदाहरणानि अपि तत्र दृष्टानि। तत्र आङ्ः परस्य लभेर्नुं स्यादयादौ प्रत्ययविवक्षिते इति तत्र पूर्वमेव अर्थः दृष्टः आसीत्। ततः प्रकृते तत्र उक्तं नुमि कृते अदुपधत्वाभावात् ण्यदेव भवति इति। यादिः परतः अत्र ण्यदेव भवति इत्युक्तं यत् न भवति इति भावः। अदुपधत्वं न लभ्यते नुमि सति, अतः आलम्भ्यो गौः इति उदाहरणं तत्र साधितं। ततः अग्रे अस्माभिः सूत्रं पठितम् उपाप्रशंसायाम् इति। उप इत्येतस्मात् उपसर्गात् परतः लभधातोः प्रशंसार्थे गम्यमाने तत्र नुं भवति। उपलम्भ्यः साधुः इति उदाहरणं तत्र साधितम् अस्माभिः। ततः अग्रे दलकृत्यं दृष्टं स्तुतौ किम् उपलब्धुं शक्यः उपलभ्यः इति। ततः शकिसहोश्च इति सूत्रम् अग्रे अस्माभिः पठितम्। तत्र शक्यं सह्यम् इति उदाहरणद्वयम् अस्माभिः दृष्टं। नाम यत् प्रत्ययः भवति, अण्यतः अपवादः एषः पठितः। ततः गदमदचरयमश्चानुपसर्गे इति सूत्रमग्रे पठितं। गदादिभ्यः एतेभ्यः यत् इति प्रत्ययः भवति। गद्यं मद्यं चर्यम् इति पठितं। चरधातोः विषये तु तत्र विशेषः पठितः। चरेराङि चागुरौ, नाम आङि पूर्वकतया तत्र अगुर्वर्थे अगुरोः अर्थे तत्र यत् भवति, अतः आचर्योदेशः इति पठितं। गन्तव्यः इति तस्य अर्थः भवति। तदनन्तरम् अगुरौ किम् आचार्यो गुरुः इति पठितं। यमेः नियमार्थं सोपसर्गान् मा भूत् इत्युक्तं। नाम यम् इत्येतस्मात् यत् तत्र पूर्वदुपधादित्यनेनैव सिद्धः भवति, अतः तस्य ग्रहणमत्र नियमार्थं भवति। सोपसर्गात् मा भूत् इति कः यत् इति भावः। ततः तत्र प्रयाम्यम् इति ण्यति साधितं, परन्तु नि उपसर्गपूर्वकात् तु यत् भवत्येव इत्युक्तं। निपूर्वात् स्यादेव, तेन तत्र न भवेद् तत्र न भवेद् विनियम्यम् इति वार्तिके तथा प्रयोगः दृश्यते। अतः वार्तिके प्रयोगसामर्थ्यात् निपूर्वकात् यत् वक्तुं शक्यः यमधातुः। तदनन्तरम् अग्रे उक्तम् एतेन अनियम्यस्य नायुक्तिः त्वया नियम्याननु दिव्यचक्षुषा इत्यादि व्याख्यातम्। ततः परं नियमे साधुरिति वा इति चापि अग्रे अस्माभिः पठितम्। तदनन्तरम्
नाम नियमसाधुरिति वा नाम प्रकारान्तरेण नाम तद्धित यत् प्रत्ययः यः तत्प्रत्ययं पुरस्कृत्यापि इदं सिद्ध्यति इति भावः। ततः अग्रिमं सूत्रं पठितम् अवद्यपण्यवर्या गर्ह्यपणितव्या निरोधेषु इति। अवद्यादयः त्रयः गर्ह्यादिषु त्रिषु अर्थेषु निपात्यन्ते इति पठितम्। तत्र उक्तं वदेः नै उपपदे वदः सुपिकपि च इति यत्क्यपोः प्राप्तयोः यदेव भवति सोऽपि गर्हायाम् एव इति उभयार्थं निपातनम् इत्युक्तम्। ततः अवद्यं पापं गर्हे किम् अनुद्यं गुरुनाम तद्धि न गर्ह्यं वचनानर्हं च इति तत्र उक्तम्। ततः प्रकृते अस्मिन्नेव सन्दर्भे स्मृतिश्लोकः कश्चन पठितः आत्मनाम गुरोर्नाम नामातिकृपणस्य च श्रेयस्कामो न गृह्णीयात् ज्येष्ठापत्यकलत्रयोः इति। ततः अन्यानि अपि उदाहरणानि सूत्रस्य दृष्टानि तत्र पण्यो गौः व्यवहर्तव्या इत्यर्थः पाण्यम् अन्यत् स्तुत्यम् अर्हः स्तुत्यम् अर्ह्यं स्तुत्यर्हम् इति अर्थः कस्य पाण्यम् इत्येतस्य। तत्र अनिरोधार्थे तु तत्र उक्तम् अनिरोधः अप्रतिबन्धः भवति तस्मिन् विषये वृङः यत् वृङ् धातोः यत् इति निपात्यते इति। शतेन वर्या कन्या इति उदाहरणं तत्र दृष्टं वृत्त्या तु अन्या इति च तत्र पठितं। वृत्त्या इत्यस्य क्यपासिद्धिः कृता। तदनन्तरं वह्यङ्करणम् इति सूत्रं पठितं वहन्ति अनेन इति वह्यं शकटम् इति उदाहरणं दृष्टं। नाम वह्यम् इति वह्य इति शब्दः अत्र यदन्तः निपात्यते इति तत्र करणार्थः नाम एवं करणार्थः यदि गम्यमानः भवति तदा प्रत्युदाहरणं तत्र दृष्टं करणं किं वाह्यं वोढव्यम् इति। तदनन्तरम् अर्यस्वामिवैश्ययोः इति सूत्रम् अस्माभिः दृष्टं। तत्र ऋगतौ अस्मात् यत् इत्युक्तं ण्यतोपवादः इति च। ततः अर्यः स्वामिवैश्यो वा इति उदाहरणं दृष्टं। प्रत्युदाहरणं तु आर्यो ब्राह्मणः प्राप्तव्यः इत्यर्थः इत्युक्तं। तदनन्तरम् उपसर्या काल्या प्रजने इति सूत्रम् अस्माभिः पठितं। तत्र प्रजने नाम गर्भग्रहणे प्राप्तकाला यदि काचित् गौः भवति तादृशस्य अर्थे तत्र उपसर्या गौः इति उदाह्रियते। यद्यपि सूत्रे गोः प्रसङ्गः नास्ति परन्तु गोः कृतेव अस्य प्रयोगस्य रूढिः इति कृत्वा एवम् उक्तम्। उपसर्या गौः गर्भाधानार्थं वृषभेण उपगन्तुं योग्या इत्यर्थः। गवादिभिन्नस्थले नाम मानवेषु वा अथवा इतरप्राणिषु वा अस्य प्रयोगः कर्तुं शक्यः इति चिन्तनीयं। तादृशः प्रयोगः द्रष्टव्यः। ततः प्रजने काल्या इति किम् उपसार्या काशी इति। अत्र यत्र न भवति ण्यत् भवति वृद्ध्यादिकं कृत्वा उपसार्या इति भवति। प्राप्तव्या इति तस्य अर्थः भवति। तदनन्तरम् अजर्यं सङ्गतम् इति सूत्रम् अस्माभिः पठितं पठ्यमानं च अस्ति। तत्र सङ्गतविषये गम्यमाने नै पूर्वात् जृ धातोः कर्तरि यत् इति प्रत्ययः भवति। नाम यत् प्रत्ययः निपात्यते इति भावः। अजर्यशब्दः यदन्तः निपात्यते अत्र सूत्रे इति भावः। न जीर्यति इति अजर्यम् एवं खलु। ततः उक्तं यत्
तेन संगतम् आर्येण रामाजर्यं कुरु द्रुतम् इति भट्टिः। भट्टिकाव्ये तत्र उदाहरणमपि दर्शितं व्याख्यात्र। अत्र चर्चा प्रचलन्ती अस्ति। इतोपि अत्र प्रयोगः अस्माभिः द्रष्टव्यः वर्तते। सः प्रयोगः पश्चात् द्रक्ष्यते। ततः पूर्वं प्रकृते इदानीं गतपाठस्य अन्ते अस्माभिः काः पङ्क्तयः पठिताः व्याख्यायाः इति एकवारं पठित्वा अग्रे गमिष्यामः। तत्र गर्भग्रहणे प्राप्तकाला चेदिति गर्भग्रहणे प्राप्तकाला स्त्रीपशुव्यक्तिः विवक्षिता चेत् उपसर्या इति निपात्यते। उपपूर्वकात् सृधातोः यदिति फलितम्। ण्यतोपवादः अजर्यं कर्तरि यदिति कर्तरीति वक्तव्यम् इति वार्तिकम्। निपातनात् कर्तरीति लभ्यते इति तदाशयः। सङ्गतमिति संगतं संगमः न जीर्यतीति अजर्यमिति मित्रत्वमिति शेषः जरित्रि न भवति इत्यर्थः। अत्र भट्टिप्रयोगमाह तेनेति। हे राम, तेन आर्येण अजर्यम् अनश्वरं संगतं संगमं द्रुतं कुरु इति अन्वयः। एवं खलु इति एतावत् पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे अस्य कृदन्ते कृत्यप्रकरणस्य चतुर्थः पाठः सम्पन्नः अभूत्। अधुना तावत् कृदन्ते कृत्यप्रकरणस्यास्य अस्माकं क्रमे पञ्चमः पाठः अग्रिमः पाठः एषः आरब्धो भवति। तत्र पञ्चमे अस्मिन् पाठे अग्रे पठनीयम् अस्ति। व्याख्याता कथयति ननु मृगैः अजर्यं जरसा इत्यत्र संगतशब्दाभावात् कथं यदिति आह मृगैरित्यादि मूले पश्यतु। मृगैरजर्यं जरसोपदिष्टम् अदेहबन्धाय पुनर्बबन्ध। मृगैरजर्यं जरसोपदिष्टम् अदेहबन्धाय पुनर्बबन्ध इति काव्यप्रयोगः कश्चन। इत्यत्र तु संगतमिति विशेष्यम् अध्याहार्यम् इति। काव्येषु अध्याहारबलेन अपि संगतिः क्रियते। न केवलं काव्येषु, शास्त्रे बहुत्र वयम् अध्याहारद्वारा वाक्यसमन्वयनं वाक्यार्थस्य ज्ञानम् अथवा तत्र तस्य संगतिं च वयं कुर्मः। अतः संगतम् इति विशेष्यस्य अध्याहारद्वारा प्रकृते अपि मृगैः अजर्यम् इत्यत्र अजर्यम् इति प्रयोगः सिद्धः भवति, क्लेशो नास्ति इति। व्याख्याता कथयति कालिदासकाव्यमिदं कालिदासस्य इदं काव्यं भवति इति भावः। समीचीनम्। अग्रे दलप्रयोजनं पृच्छते। किं संगतं किम् इति। तत्र कथयति अजरिता कम्बलः। कथयति त्रिजन्तं, अत्र यत्न भवति तत्र जृ धातोः तृच् भवति, धातोः गुणः भवति, इडागमः भवति, अजरिता नया समासः भवति अजरिता। अजरितृ इति शब्दस्य अजरिता इति साध्यते।
खलु व्याख्याते अत्र सङ्गतशब्दाभावात् न यदिति भावः प्रकृते सङ्गतशब्दः विशेष्यभूतः नास्ति इति कृत्वैव प्रकृते तत्र यत् इति न भवति परन्तु त्रिजे एव भवति इति भावः। नाम इदं कम्बलः वा कम्बलम् अजरिता कम्बलः नाम अयं कम्बलः यः अस्ति सः अजरिता वर्तते न जरिता अजरिता इति जीर्णावस्थाविशेषं न प्राप्नोति इति एवं खलु। अग्रे कथयति भावेत्विति मूले अस्ति खलु पङ्क्तिः पठनीया। भावे तु सङ्गतकर्तृकेऽपि ण्यदेव अजार्यं सङ्गतेन यतः नै पूर्वात् जीर्यतेः कर्तरि यत् सङ्गतं चेद् विशेषम् इत्युक्तं खलु। कर्तरि एव इत्यपि अस्ति भावार्थः यदि अस्ति एवं खलु तदा चेत् सङ्गतकर्तृकेऽपि नाम सङ्गतः तत्र विशेष्यभूतः अस्ति चेदपि यत् न भवति ण्यदेव भवति अजार्यं सङ्गतेन। सङ्गतमिति कर्तृत्वेन तत्र यदि उपस्थितं भवति तर्हि व्याख्याते भावस्य सङ्गतकर्तृकत्वेपि सङ्गतस्य प्रत्ययवाच्यत्वाभावात् न यदित्यर्थः। सङ्गतः तत्र विशेष्यत्वेन न तिष्ठति कस्य अजर्यम् इत्येतस्य न विशेष्यत्वेन न तिष्ठति यदि तर्हि प्रत्ययार्थं सः विशेष्यः अथवा तद् विशेष्यं न कथयति इति कृत्वा प्रकृते यदपि न भवति ण्यदेव भवति इति भावः। यतः सूत्रार्थे तत्र उक्तं नाम कर्तरि अयं यत् निपात्यते भावे न निपात्यते इति भावः। समीचीनम् इति कश्चन विशेषः अत्र वर्तते। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे व्याख्याता इङ्गितं करोति वदः सुपि मूले पश्यामश्चेत् वदः सुपि क्यप्च इत्यस्ति। तत्र सूत्रस्य पदच्छेदं पश्यामः। वदः पञ्चम्यन्तं पञ्चमी विभक्तेः एकवचनान्तं भवति सुपि इति सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं भवति। क्यपु इति प्रथमान्तं भवति। च इति तु अव्ययपदं भवति। सम्यक् प्रकृते गदमदचरेमश्चानुपसर्गे इत्यतः अनुपसर्गे इति धातोः प्रत्ययः परश्च इति च अनुवर्तते इति भावः। विशेषः उच्यमानः अस्ति उत्तरेति व्याख्यातमूलं प्रति इङ्गितं उत्तरेति किमुक्तं मूले तत्र उत्तरसूत्रादिह भावे इति अपकृष्यते। तर्हि इतः उत्तरसूत्रं नाम इदं सूत्रं तत्र षडुत्तरशततमं सूत्रं वर्तते। उत्तरसूत्रं किं भवति अष्टोत्तरशततमं सूत्रं भवति उत्तरसूत्रं। सम्यक् तर्हि तत्र तस्मात् नाम अग्रिमं भुवो भावे इति सूत्रं भवति। अग्रिमं सूत्रं सप्तोत्तरशततमं सूत्रं तस्मात् भावे इति अपकृष्यते। तदेव व्याख्याता कथयन्ति भुवो भावे इति उत्तरसूत्रात् भावे इति अपकृष्यते इत्यर्थः। कथयति भूधातोः अकर्मकत्वेन उत्तरसूत्रे भावग्रहणस्य वैयर्थ्यादिति भावः। भुवो भावे तथा किमर्थं वक्तव्यं भुवः इति एव उत्तरतः सूत्रं पठनीयं। तर्हि तत्र भावे इति कथनस्य अपेक्षा एव नास्ति। भूधातुः अकर्मकः अकर्मकत्वात् तस्य भावे एव कृत्यप्रत्ययः भविष्यति। अतः तत्र भावे इति यद् पठितं तद् अत्र सूत्रे स्वीकुर्मः। एवम् अपकर्षणमपि सूत्रेषु भवति। अनुवर्तनं तु
वयं प्रायशः पश्यामः एव, परन्तु अपकर्षणमपि वयं तत्र पूर्वमपि पठितवन्तः सन्ति, अग्रे अपि वयम् अपकर्षणेन सूत्रार्थान् पूरयिष्यामः। प्रकृते चापि वयम् अपकर्षणद्वारा अस्य सूत्रस्य अर्थं पश्यन्तः स्मः, पठन्तः स्मः। समीचीनम्। आम्, अग्रे कथयति। तत्र व्याख्यातः अनुपसर्गे इति वदः सुप्यनुपसर्गग्रहणम् इति भाष्यात् इति भावः। तथा वा? अथवा अनुपसर्गे इत्येतस्य अनुवर्तनं कर्तव्यं वा इति। यतः प्रकृते इतः पूर्वम् अजर्यन् सङ्गतम् उपसर्याकाल्या प्रजने अर्यस्वामि वैश्ययोः। अनुपसर्गे इति अनुवृत्त्या न लभ्यते। अथवा गदमदचरयोश्च अनुपसर्गे ततः मण्डूकप्लुत्यात्र अनुपसर्गे इति आनयम् इत्यपि, परन्तु तथा नात्र उच्यमानं वर्तते। व्याख्याता कथयति तत्र वदः सुपि अनुपसर्गग्रहणमिति भाष्ये तथा उक्तं वर्तते। अस्तु, भाष्यस्य वचनमपि मण्डूकप्लुत्या सिद्धं भवति वा इति द्रष्टव्यं। यतः तत्र मण्डूकप्लुत्यर्थं भाष्यकारस्य अनुज्ञा अस्ति इति मन्तव्यम्, अथवा अस्माभिः भाष्यमपि अत्रत्यमेकवारं द्रष्टव्यं। परन्तु सद्यः तु व्याख्यापङ्क्तिं पुरस्कृत्य वदः सुपि अनुपसर्गग्रहणं, वदः सुप्युपपदे सति अनुपसर्गग्रहणं कर्तव्यमिति भाष्ये तथा उक्तं वर्तते। अतः अत्र सुबन्तम् उपसर्गभिन्नमेव किञ्चन अपेक्षितं भवति इति भावः। क्यप् चा इत्युक्तं खलु। अतः यदपि पक्षे भविष्यति इत्यपि स्मर्तव्यम्। चकारात् यदपि अत्र स्वीक्रियते, तदेव मूले उक्तवान् खलु। वदेर्भावे क्यप् स्यात् चाद् यत् अनुपसर्गे सुप्युपपदे। उदाहरणद्वयं प्रस्तूयते। किन्तु ब्रह्मोद्यं ब्रह्मवद्यम् इति, एवं खलु। अत्र ब्रह्म इति उपपदे सति वद इति धातोः क्यप् अपि च यत् भवति इति भावः। रूपद्वयमस्ति खलु, ब्रह्मोद्यं ब्रह्मवद्यं। क्यपि सति तत्र व्याख्याते वदेः क्यपि वचि स्वकीयजादिनाङ्किति इति सम्प्रसारणं, वकारस्य उ इति सम्प्रसारणं भवति। पूर्वरूपादिकं कृत्वा उद्य इति लभ्यते। ब्रह्मन् इति भवति, नकारलोपः भवति, ब्रह्म उद्य उदय एवं खलु। ब्रह्मोद्य गुणसन्धिं कृत्वा ब्रह्मोद्य इति विभक्तिकार्यं कृत्वा ब्रह्मोद्यम् इति रूपं साधयामः। तत्र ब्रह्मणः वदनम् इति विग्रहः अथवा अर्थः अस्य प्रयोगस्य अस्माभिः ज्ञातव्यः भवति। सम्यक्। अग्रे कथयति व्याख्याता वस्तुतस्तु नेह भावग्रहणम् अपकृष्यते। अन्यः अपि प्रयोगः अस्ति खलु। कः? ब्रह्मवद्यं। सः यतः पक्षे साधनीयः। यतः पक्षे निमित्ताभावे सम्प्रसारणं न भवति, अतः वद् तथैव तिष्ठति। ब्रह्मवद्यम् इति रूपं तत्र सिद्धं भवति। किं कथयति? वस्तुतस्तु न इह भावग्रहणम् अपकृष्यते। भावग्रहणस्य अपकर्षणं नात्र भवति इति। कुतः? तत्र भावग्रहणम् उत्तरार्थमिति भाष्यात् इति मतमनुसृत्याः कर्मणि
प्रत्ययौ इत्येके इति मूले उक्तम् अस्ति खलु। कर्मणि प्रत्ययौ कौ प्रत्ययौ एतेन सूत्रेण क्यप् अपि च यत् एतौ द्वौ प्रत्ययौ यौ विधीयेते तौ इत्यर्थः। अग्रे कथयति क्यव्यतावित्यर्थः। तत् मयापि स्पष्टीकृतमेव, व्याख्यात्रापि उच्यमानमस्ति एव। मूले उक्तम् उपसर्गे तु ण्यदेव अनुवाद्यम् अपवाद्यं तदा चेत् यत् न भविष्यति तदा ण्यदेव भविष्यति। नाम हलन्तलक्षणः ण्यत् तत्र भविष्यति इति भावः। अनुवाद्यम् अपवाद्यम् इत्यादीनि एव रूपाणि, नाम भावे कर्मणि वा यथा यथं तत्र अवगन्तव्यम् इति अत्र एतत् सूत्रगतः कश्चन विशेषः भवति। अग्रिमं सूत्रम् अधुना वयमत्र पठामः। सूत्रं भवति भुवो भावे इत्यस्ति। तत्र भुवः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। भावे इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। प्रकृते तत्र आम् वदः सुपि क्यप् च इत्यतः सुपि क्यप् इत्यनयोः अनुवर्तनम् अनुपसर्गे इत्येतस्य च अनुवर्तनं मण्डूकबलुत्या भवति अथवा भाष्यस्वारस्यात् भवति। धातोः प्रत्ययः परश्च इत्यादिकं सर्वमत्र सम्बध्यते। समीचीनं। तर्हि कः अर्थः इति चेत् मूले तावत् क्यप् स्यात् इत्येव उच्यमानं वर्तते, तावदेव। भू इति धातोः भावे क्यप् इति प्रत्ययः भवति। भू धातु अकर्मकः भावे एव भवति इति स्पष्टमेव, तथापि भावे इति उत्तरार्थमिति भाष्यस्वारस्यमस्ति इति अधुनैव अस्माभिः पठितं। कथ्यते ब्रह्मणः भावः ब्रह्मभूयम्, अत्रापि सुप्युपसर्गे इत्येव, एवं खलु। ब्रह्मणः भावः ब्रह्मभूयम् इति भवति। यति सति भूय इति तत्र शब्दः सिद्धः भवति, उपपदमपि स्वीकृत्य ब्रह्मभूय इति साधयामः, ततः विभक्तिकार्ये कृते सति ब्रह्मभूयम् इति सिद्ध्यति। कित्वान्न गुणः इति कथयति। क्यप् कित् वर्तते, अतः कृत्वा गुणः न भवति, अन्यथा तत्र सार्वधातुकार्धातुके इत्यनेन गुणः अवादेशश्च वान्तो हि प्रत्यये इत्यनेन भवति स्म इति भावः। एवं खलु। क्लीबत्वं लोकात् अस्तु। भावे एवमपि क्लीबत्वं भवति इति पूर्वमुक्तमेव अस्ति। अग्रे कथयति भव्यम् इति भाव इत्यर्थः। मूले उक्तं खलु सुपीत्येव, सुप्युपपदे एव क्यप् भवति भूधातुः, नान्यथा। यदि उपपदं किमपि नास्ति तदा तु तत्र यदेव भवति इति भावः। केन अचोयत् इति किल। अतः भव्यं कः अर्थः, भावः इत्यर्थः। अग्रे उच्यते अनुपसर्गे इत्येव प्रभव्यम्। उपसर्गः अपि यदि अस्ति तदा अपि अयं क्यप् न भवति, परन्तु यदेव प्रभव्यम् इति भावः। कथयति भव्यम् इत्यत्र कथयन् अस्ति इति पश्यामः। अत्र सुगुपपदत्वाभावात् यदेव गुणः वान्तो हि प्रत्ययति अवादेशः अस्तु। प्रभव्यं प्रभावः इत्यर्थः। प्रभावः इत्यत्रापि भावार्थकः घञ् अस्ति खलु, अतः पर्यायशब्देन व्याख्यायाम् उक्तम्। सम्यक्। ततः अस्मिन् सूत्रे तु एतावानेव विशेषः वर्तते। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति
हनस्तच इति। हनः इति प्रथमं पदं षष्ठ्यन्तं, हन् इति इत्येतस्य षष्ठीविभक्तेः एकवचनान्तं भवति। ता इति तु लुप्तप्रथमान्तं भवति। च इति अव्ययपदं भवति। सम्यक्। गतमदचरयमश्चानुसर्ग इत्यतः अनुसर्ग इत्यनुवर्तते। वदः सुपि क्यप् च इत्यतः सुपि अपि च क्यप् इति अनुवर्तते। भो भावे इत्यतः भावे इत्यनुवर्तते। वा धातोः प्रत्ययः परश्च एते अधिकाराः च अत्र सम्बध्यन्ते। अतः मूले उच्यते, सूत्रार्थः उच्यते, अनुपसर्गे सुप्युपपदे हन्तेः भावे क्यप् स्यात् तकारश्चान्तादेशः इति। व्याख्याता कथयति, अन्तादेश इति प्रकृतेरिति शेषः, प्रकृतेः अन्तादेशः अयं भवति इति भावः। एवं खलु। अग्रे कथयति, भावे किं घात्यो नैव, उदाहरणमादौ पश्यामः। मूले किं, ब्रह्मणः हननं ब्रह्महत्या, सुप्युपपदत्वम् अपेक्षितं भवति। ब्रह्मणः हननं ब्रह्महत्या, ब्रह्म इति उपपदे सति, ब्रह्मन् इति उपपदे सति नाम नकारस्य लोपादिगमन अनन्तरं भवति। तत्र हन् धातोः क्यप् प्रत्ययः, नकारस्य तकारादेशः, ब्रह्महत्य, ब्रह्महत्य, अदन्तलक्षणष्टाप् ब्रह्महत्या इति प्रयोगः तत्र सिद्धः भवति। एवं खलु। स्त्रीत्वं लोकात्, भावेव खलु। तर्हि भावे स्त्रीत्वं कथं दृश्यते चेत् लोकात्, लोके तथा व्यवह्रियते, अतः लिङ्गं लोकात् भवति। प्रकृते अपि स्त्रीत्वं लोकात् गृह्यते, संस्कृतलोके तथा व्यवहारः अस्ति इति भावः। अत्र एकः विशेषः इति उच्यते, हत्या इति स्वतन्त्रः प्रयोगः असाधुः, भाषान्तरेषु प्रयुज्यते किल, तस्य हत्या कृता इति न भवति। सुप्युपपदे सत्येव हन् इति धातोः क्यप् अपि च नकारस्य तकारादेशः, नान्यथा इति भावः। व्याख्याता कृते भावे किं नाम, एतत् प्रत्युदाहरणं मूले न दत्तमस्ति, व्याख्याता एतत् दलकृत्यं प्रस्तुवन् अस्ति। भावे किं घात्यो वृषलः इति। अत्र क्यप् न भवति खलु, अपि तु हलन्तलक्षणः णिदेव भवति। णिति च परतः तत्र कुत्वं भवति। एवं खलु। हो हन्ते ऋणन्येषु इति हकारस्य घकारः भवति। घात् अपि च उपधावृद्धिरपि भवति। घात् या घात्य, घात्यः वृषलः अथवा मारणीयः, हननीयः। अत्र भावार्थः नास्ति, कर्मार्थः अत्र वर्तते। अतः हनस्तच इति विशेषः अत्र न प्रवर्तते इति भावः। अथवा घात्यः दुष्टः, घात्यः रावणः इति वा तत्र वक्तुं शक्यते। एवं खलु। अनुपसर्गे किं, प्रघातः। एवं खलु। प्रकृते प्र इति उपसर्गः वर्तते, अतः कृत्वा प्रकृते क्यप् न भवति। एवं खलु। तर्हि प्रघात इत्यत्र कः प्रत्ययः भवेत्? अयं घञ् प्रत्ययः अत्र भवति। प्र उपसर्गपूर्वात् हनधातोः घञ् सति हनस्तोचिण्णलोः इति भवेत् वा इति द्रष्टव्यं। तत्र किमुच्यते, हन्तेः तकारः अन्तादेशः स्यात् चीणि
णिल्वर्जे चिण् नीति णिति चिण् एवं खलु हनः तकारादेशः भवति नीति णिति प्रत्यये परतः चिण्णलौ वर्जयित्वा। तर्हि अत्र चिण्णलवर्जः अस्ति एव खलु, अतः तेन हक् नकारस्य तकारादेशः भवति प्रघाता इति रूपं तत्र सिद्धं भवति। न तु क्तान्तमिदमिति भ्रमणीयं। व्याख्यातः वदति निरूपपदं हत्या इति तु असाध्येव। सः विचारः अस्माभिः कृतः, व्याख्यात्रापि उच्यमानः अस्ति। निरूपपदत्वेन हत्या इति कैश्चित् यद् प्रयुज्यते सः तु प्रयोगः न युज्यते, असाधुः सप्रयोगः, सः प्रयोगः असाधुरिति भावः। सम्यक्। ततः अस्मिन् सूत्रे एतावानेव विशेषः वर्तते। येन अग्रिमं सूत्रं वयं पठामः। व्याख्याता इङ्गितं करोति एतिस्तु एतिस्तुषा स्फुरुदृजुषः क्यप् एतिस्तुषा स्फुरुदृजुषः क्यप् इति सूत्रे द्वे पदे स्तः। एतिस्तुषा स्फुरुदृजुषः इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। क्यप् इति प्रथमान्तं भवति। व्याख्याता कथयति एति स्तु शास् ऋ दृ जुष् येषां षण्णां समाहारद्वन्द्वात् पञ्चमी। एतिश्च स्तुश्च शाश्च एवं वृश्च दृश्च जुश्च एतिस्तुषा स्फुरुदृजुष్ तस्मात् एतिस्तुषा स्फुरुदृजुषः एति स्तुषा स्फुरुदृजुष్ सप्त षड् धातवः अत्र पठिताः वर्तन्ते। समीचीनं। व्याख्याता कृते सुप्यनुपसर्गे भावे इति निवृत्तम्। सम्यक्। अतः धातोः प्रत्ययः परश्च एतादिकमेव एते एव अत्र अनुवर्तन्ते अधिकाराः। तदा एभ्यः क्यप् स्यादिति सूत्रार्थः द्रष्टव्यः। मूले किमुच्यते? एभ्यः नाम केभ्यः? एते इणादयः ये सन्ति, नाम एत्यादयः सन्ति। एति इत्यनेन इण् इति धातुः ग्राह्यः। एभ्यः क्यप् इति प्रत्ययः भवति। सम्यक्। इति अस्ति। अस्मिन् सूत्रे एतावानेव विशेषः। अत्र कश्चन विशेषः वक्तव्यः अस्ति इतोपि, नाम इत्यः स्तुत्यः इत्यादीनां रूपाणां साधनाय कश्चन विशेषः, नाम तत्र तुगागमः वक्तव्यः वर्तते। तदर्थम् अग्रिमं सूत्रम् इदानीम् अस्माभिः अत्र पठनीयम् अस्ति। व्याख्याता सूत्रं प्रति इङ्गितं करोति ह्रस्वस्य। मूले पश्यामश्चेत् ह्रस्वस्य पिति कृति तुकु इत्यस्ति। ह्रस्वस्य इति षष्ठीविभक्तेः एकवचनान्तं भवति। पिति इति सप्तम्यन्तं भवति। कृति इत्यपि सप्तम्यन्तं भवति। तुक् इति प्रथमान्तं भवति। छेच इति सूत्रपठनवेलायाम् इदं सूत्रम् अस्माभिः स्मृतम्। तत्र प इति यस्य सः पित् तस्मिन् पिति इति अत्र विग्रहः ज्ञेयः। अन्येषु पदेषु तु समासः न विद्यते। व्याख्याता कथयति स्पष्टम् इति न व्याख्यातं। नाम सूत्रस्य पदानि तथा सरलानि वर्तन्ते, स्पष्टानि च वर्तन्ते, यत् अस्य सूत्रस्य व्याख्यायाः अपेक्षैव नास्ति भोः इति। अर्थः स्पष्ट एव अस्ति। नाम पित् कृत् परतः यदि भवति, नाम तादृशः कृतसंज्ञकः प्रत्ययः यः पित् भवति,
सः यदि परतः भवति तदा तस्मात् पूर्वं विद्यमानस्य कस्यचित् ह्रस्वस्य तुगागमः भवति। तुक् च कित् अस्ति, कित् अस्ति इति कृत्वा आद्यन्तौ टकितौ इति परिभाषाद्वारा यस्य ह्रस्वस्य वक्ष्यते तस्य ह्रस्वस्य अन्तावयवत्वेन स्थास्यति इति भावः। समीचीनम्। एवञ्च तुगागमविशेषः अयं पठितः। अपि च गतसूत्रेण क्यब्विधानं परिगणितेभ्यः धातुभ्यः अस्माभिः पठितं। रूपाणाम् इदानीं सिद्धिः कर्तव्या वर्तते। व्याख्याता प्रथमम् उदाहरणं कथयति इत्य इति। मूले अस्ति खलु इत्यः कथयति इणः क्यपितुक् नाम इणगतौ इति धातुः भवति। तस्य णकारस्य इति संज्ञा भवति इ इत्येव अवशिष्यते। क्यपि प्रत्यये परतः तुगागमः भवति। अतः इ त य इत्या विभक्तिकार्ये कृते इत्यः इति रूपं सिद्धं भवति। इणधातुः सकर्मकः, अतः तत्र कर्मणि अयं प्रयोगः सिद्धः भवति। इत्यः ग्रामः, इत्यन्नगरम्, इत्या नगरी इत्यादयः प्रयोगाः अत्र साधयितुं शक्याः। अग्रे उदाहरणान्तरं वर्तते। स्तुत्यः। ष्टुयस्तुतौ धातुः अस्माभिः पठितः जानीमः। अयमपि धातुः सकर्मक एव वर्तते। धात्वादेशः सः इति कृत्वा स्तु इति धातुरूपम् अस्माकं सविधे लभ्यते। अतः स्तु इति धातोः वदस्य नैव एति स्तुषा सुरुदृशः क्यप् इत्यनेन सूत्रेण क्यप् भवति। तस्य य अवशिष्यते। ह्रस्वस्य प्रतिकृते तुक् इत्यनेन तुक् भवति। स्तु त य स्तुत्य विभक्तिकार्ये कृते सति स्तुत्यः इति रूपं सिद्धं भवति। स्त्रीलिङ्गे चेत् स्तुत्या इति वक्तव्यं, नपुंसकलिङ्गे चेत् स्तुत्यम् इति वक्तव्यं। कर्मणि प्रयोगः अयं कृत्यान्तः। व्याख्याता कथयति उपेयम् इत्यत्र तु ईङो दैवादिकत्वाद्यत्। उपेयम् इत्यत्र इणधातुं नावगच्छन्तु। तत्र उपपुसर्गपूर्वकात् ईङ् इति धातुः वर्तते दैवादिकः। तस्मात् यत् प्रत्ययः क्रियते। उप इ य गुणः भवति उपे य तावदेव। दिवादिगणे अस्माभिः अयं धातुः पूर्वं पठितः वर्तते। धातुरयं गत्यर्थकः भवति, तत्रैव गणे पठ्यते। अग्रे क्यब्विधायके सूत्रे वयं शास् इति धातुं पश्यन्तः स्मः। अस्माभिः पूर्वं दशगण्यां शासु अनुशिष्टौ इति धातुः पठितः अदादिगणे। शासु इच्छायाम् इत्यपि अदादावेव धातुः पठितः। सकर्मकत्वं धातुद्वयस्यापि वर्तते। अनुशिष्ट्यर्थकः तु धातुः द्विकर्मकः भवति। अस्तु, तत्र शास धातोः एतिस्तु शास् इत्यादिना सूत्रेण क्यप् प्रत्ययः, तस्य य अवशिष्यते। शास् य इत्यवस्थायाम् इत्वं प्रकृते स्मारयन्नस्ति ग्रन्थकारः। तत्र शास इदं हलोः इति सूत्रं पठितं खलु। शासः उपधायाः इत् स्यात् अङि हलादौ क्ङिति च इति तस्य अर्थः अस्माभिः दृष्टः। अपेक्षितानि सर्वाणि अपि निमित्तानि प्रकृते अपि भवन्ति। अतः शासः यः आकारः, तस्य आकारस्य स्थाने इदादेशः भवति। अतः शिस् य ततः इत्वे सति तत्र
शासिवसिगसीनाञ्च इत्यनेन सूत्रेण शिस् इत्यत्र यः सकारः तस्य सकारस्य षत्वं भवति। शिष्य शिष्या विभक्तिकार्ये कृते शिष्यः इति भवति। स्त्रीलिङ्गे शिष्या, नपुंसकलिङ्गे शिष्यम् इति कर्मणि प्रयोगाः अत्र ज्ञेयाः। समीचीनम्। अग्रे धातुः वृ इति वर्तते। एति स्तुषास् वृ। तत्र व्याख्याता कथयति व्रियो ग्रहणमिति मूले उक्तं। मूले किमुक्तं? वृ इति व्रियो ग्रहणं न वृङः, नाम वृञ इत्येतस्य धातोः प्रकृते ग्रहणं भवति, नाम ङितः ग्रहणं भवति। यः तु वृङ् सम्भक्तौ इति वर्तते ङित्, तस्य ग्रहणं न भवति। ङितः वृञ इति वर्णार्थकस्य एव प्रकृते ग्रहणं भवति इति भावः। अतः क्यपि परतः तुकि च सति वृत्यः इति रूपं सिद्धं भवति। शिष्यः इत्यत्र तु तुक् प्रसङ्गः नास्ति, परन्तु वृत्यः इत्यत्र इत्यः स्तुत्यः इत्यादिवत् तुक् प्रसङ्गः वर्तते एव। व्याख्याता कथयति वार्तिकमिदं नाम वृ इति व्रियो ग्रहणं न वृङः इति यदुक्तं तद् वार्तिकं वर्तते इति। अग्रे कथयति न वृङ इति वृङ् सम्भक्तौ इति ङितः क्रय्यादिकस्य न ग्रहणमिति इत्यर्थः। एवं किल। अग्रे उच्यते वृङस्तु वार्या ऋत्विजः इत्यस्ति। वृङ् इति यः धातुः तस्मात् तु क्यबेव भवति इति भावः। हलन्तलक्षणः क्यप् ऋहलोर्ण्यत् इत्यनेन। तदेव व्याख्याता कथयति अवश्यं भजनीयाः इत्यर्थः। कथयति अत्र वृङ् सम्भक्तौ इत्यस्मात् ण्यद् इत्यर्थः। एवमेव अत्र धातुः अपि भिन्नः, वृङ् सम्भक्तौ इति। अत एव उक्तं खलु वृङस्तु, एवं खलु। कथयति अवद्यपण्यवर्या इति निपातनसिद्धौ यत्तु न अत्र निरोधस्य नियमस्य विवक्षितत्वात् इति अस्ति। तेन अत्र यत् न शङ्क्यः निपातितः यः सः इति भावः। एवं किल। मूले अग्रिमम् उदाहरणं प्रदत्तं पश्यामः। आदृत्यः इत्यस्ति अग्रिमम् उदाहरणं। प्रकृते आङ् उपसर्गपूर्वकः दृ इति धातुः भवति। दृङ् विदारणे इति खलु धातुः भवति। सः धातुः अत्र वर्तते। दृङ् आदरे, दृङ् आदरार्थकः। क्यप् भवति आदृय, ततश्च तुक् भवति। आदृत्य विभक्तिकार्ये कृते आदृत्यः इति प्रयोगः सिद्धः भवति। जुष् इति धातुः अग्रे प्रदत्तः वर्तते। जुषि प्रीतिसेवनयोः इति पूर्वं धातुः पठितः अस्माभिः। सम्यक्। अस्मादपि नाम अस्य जुष् इति अवशिष्यते, ईदित् अयं धातुः भवति। जुष् इति अवशिष्यते, अतः जुषि इत्यस्मात् क्यपि सति जुष्या, तुकः प्रसङ्गः अत्र नास्ति। ह्रस्वात् पित्कृतपरकत्वाभावात्, अतः जुष्यः इति प्रयोगः अत्र सिद्धो भवति। समीचीनम्। अग्रे कथयति व्याख्याता ननु वदः सुपि इत्यतः अनुवृत्त्यैव सिद्धे क्यप् ग्रहणं व्यर्थं। वदः सुपि क्यप् च, ततः क्यपः अनुवर्तनम् अत्र शक्यं खलु। पुनरपि प्रकृतसूत्रे क्यप् ग्रहणं कुतः? एवं किल। अग्रे च कथयति न च चकारानुकृष्ट यतोपि अनुवृत्तिनिवृत्तये क्यप् ग्रहणमिति वाच्यं। नाम
ततः क्यप् यदि स्यात् तर्हि तत्र चकारग्रहणसामर्थ्यात् यः यद यत् इति प्रत्ययः लभ्यते सः अपि अत्र लब्धः स्यात्। सः तु अत्र नापेक्षितः, अतः पृथक्तया अत्र क्यप् ग्रहणं कृतम् इति न वक्तव्यम् इति कथयति। चकारस्य अस्वरितत्वेन भुवो भावे इत्याद्युत्तरसूत्रेषु अनुवृत्त्यभावात् इत्यत आह। नाम तस्य तु अस्वरितत्वादेव निवृत्तिः भवति चकारस्य इत्यतः क्यबुक्तिः परस्यापीति। मूले पङ्क्तिः पठनीया। किमुच्यते? पुनः क्यबुक्तिः परस्यापि ण्यतो बाधनार्था अवश्यस्तुतः। एवं खलु कथयति। ओरावश्यके इति परतः विद्यते सूत्रम्। कथयति इति विहितस्येत्यर्थः। एवं खलु ओरावश्यके इति सूत्रम् अस्माभिः अग्रे पठिष्यते वा न वा? अपेक्षितं चेत् तस्य सूत्रार्थः अत्र द्रष्टुं शक्यः। ओवर्णान्तात् धातोः णित् स्यात् अवश्यं भावे द्योत्। क्यप् तु न भवति, णित् भवति। लाव्यं पाव्यम् इति सिद्ध्यति। ओवर्णान्तात् धातोः स्तु इति धातोः पक्षे तस्य अत्र प्रवर्तनं स्यात्, अनिष्टं रूपं लब्धं स्यात् इति भावः। अतः तत्र उदाहृतं च अवश्यस्तुत्यः। अतः अवश्य इति उपपदे सति स्तु धातोः तत्र यत् प्रत्ययः एव भवति, ण्यत् तु न भवति। ण्यति सति तु वृद्ध्यादिकं स्यात्, अनिष्टं च रूपं स्यादिति भावः। अतः अवश्यस्तुति न अवश्य उपपदे सति स्तु धातुश्चेत् ओरावश्यक इत्यनेन ण्यत् न भवति। अवश्य उपपदे सति स्तु इति धातोः, परन्तु एति स्तु शास् रुद्रुजुषः क्यप् इत्यनेन क्यबेव भवति इति भावः। समीचीनम् इति कश्चन विशेषः। ओरावश्यके इति च सूत्रम् अनुपदमेव अग्रे अस्माभिः विस्तरेण पठिष्यते। सम्यक्। अग्रे कथयति। वेति काशिकेति मूले पश्यामः, वार्तिकमस्ति। शंसि दुहिगुहिभ्यो वा इति काशिका। एवं खलु? नाम शंसधातुः, दुहधातुः, गुहधातुः च एभ्यः विकल्पेन क्यप् भवति। तदेव उक्तवान् व्याख्याता। शेषपूर्णेन वार्तिकार्थं कथयन्नस्ति व्याख्याता वा क्यप् इति। शसः क्यपि शस्यं कथयति। तदभावे हलन्तत्वात् ण्यत् केन? ऋहलोर्ण्यत् इत्यनेन। एवं किल? तत्र ण्यति सति निमित्ताभावात् न लोपः न भवति। अनिदितां हरुपतहायाः क्ङिति इत्यनेन क्ङिति परतः न लोपः भवति। ण्यत् तु क्ङित् नास्ति खलु? अतः प्रकृते ण्यतः पक्षे न लोपः न भवति भावः। तत्र शंस्यम् इति भावः। एवं दुह्यम् इत्यस्ति। तर्हि क्यपः पक्षे दुह्यम्, तदभावे दोह्यम् इति भवति। सम्यक्। क्यपः पक्षे तत्र लघुपदगुणः न भवति। ण्यतः पक्षे तु लघुपदगुणस्य निमित्तं या कापि बाधः नास्ति। अतः ण्यतः पक्षे लघुपदगुणः भवति, दोह्यम् इति भवति। ततः गुह्यं,
गोह्यम् इत्यपि भवति। अतः क्यपः पक्षे गुह्यम् इति, ण्यतः पक्षे गोह्यम् इति, शंसि दुहि गुहिभ्यो वा इति पुरस्कृत्य एवं कथयति। भाष्ये त्वेतन्न दृश्यते इति भावः। भाष्ये तत् नास्ति, काशिका कृता उच्यते, परन्तु प्रयोगाः तु दृश्यन्ते। यद्गुह्यं परमं लोके इति पुराणादिषु प्रयोगाः दृश्यन्ते। भाष्येन दृश्यते तर्हि ते प्रयोगाः अपभ्रंशाः इति वा वक्तव्यम्, अथवा तेषां प्रयोगाणां साधनाय काशिकायाम् उक्ता युक्तिः, विकल्पयुक्तिः सा वा आश्रयणीया। काशिकावचने अनादरः यदि, तर्हि तत्र पृषोदरादिगणे शब्दस्य, गुह्यादिशब्दस्य अन्तर्भावं कृत्वा वा साधनीयम्, अथवा प्रयोगस्य आर्षत्वं वा तत्र कथनीयं भवतु। कथयति शस्यं शंस्यम्। ओ, व्याख्यातव्य कथयनस्ति वा, मया न दृष्टं। क्यपक्षे अनितामिति न लोपः दुह्यमिति, क्यपक्षे कित्वान् न गुणः, अत्र शंसि दुहि गुहिभ्यो वा इत्यस्य भाष्ये अदर्शनेऽपि शंसेरण्यत्क्यपौ प्रामाणिकौ इत्याह प्रशस्यस्येति। अत्र अस्ति कश्चन विचारः, नाम शंसि दुहि गुहिभ्यो वा पुनः पठामः इत्यस्य भाष्ये अदर्शनेऽपि, नाम भाष्ये न दृश्यते शंसेः ण्यत् क्यपौ, नाम शंस इति धातोः ण्यत् अपि च क्यप् प्रामाणिकौ स्तः इत्याह प्रशस्यस्येति। मूले उक्तं किमुक्तं? प्रशस्यस्य श्रः, सूत्रं पूर्वं पठितमस्ति। ईडवन्द वृशंसदुहाण्यतः इति सूत्रबलात् शंसेः सिद्धम्, इतरयोस्तु मूलं मृग्यम्। इदानीं सकृत् पूर्वं प्रशस्यस्य श्रः इति यत् सूत्रं पठितम्, अपि च तत्र सूत्रान्तरं किमुच्यमानं वर्तते? ईडवन्द वृशंसदुहाण्यतः, अनयोः अर्थः एकवारं स्मर्तव्यः। प्रशस्य शब्दस्य श इति अयम् आदेशः भवति अजाद्ययोः प्रत्ययोः इति अर्थः। तत्र श्रेयान्, श्रेष्ठः, श्रेयान् इत्यादयः प्रयोगाः साधिताः खलु। ईडवन्द इत्यादि यत् सूत्रं तत्तु अग्रे अस्माभिः पठिष्यते। कोऽर्थः? स्वरे विशेषः सः। ईडवन्द वृशंसदुह इत्येतेषां यः ण्यत् तदन्तस्य आदिरुदात्तो भवति इत्युच्यते इति सूत्रयोः अर्थः ज्ञातः। इदानीं व्याख्याता किं कथयति पश्यामः। कथयति प्रशस्यस्य शः इति निर्देशबलात् शंसेः क्यप् सिद्धः। कुतः? प्रशस्य इति प्रयोगः तत्र कृतः वर्तते, अतः क्यप् सिद्धः। सम्यक्। ईडवन्द वृशंसदुहां ण्यतः इति आद्युदात्तविधौ शंसेः ण्यदन्तत्वात् अनुवादबलात् ण्यत् सिद्धः। यत् ण्यति परतः एव तत्र नाम सूत्रेव साक्षात् उक्तम् अस्ति खलु, ण्यतः इति आद्युदात्तत्वम् उक्तं वर्तते, अतः शंसधातोः ण्यदपि भवति, ण्यत् सिद्धः। कथयति ततश्च शस्यं शंस्यम् इति रूपद्वयं सिद्धं। सम्यक्। इतरयोस्तु दुहिगुह्योः क्यब्विषये मूलं नास्ति इत्यर्थः। मूलं नास्ति, परन्तु गुह्यमित्यादयः प्रयोगाः तु दृश्यन्ते, न दृश्यन्ते इति वक्तुमेव न शक्यते इति भावः। अत्र अग्रे वर्तते किञ्चन वार्तिकं, तद्वार्तिकं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ती च नैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च कृदन्ते कृत्यप्रकरणस्यास्य पञ्चम एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।